श्रीनवदुर्गास्तोत्रं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी एकवेणी जपाकर्णा पुरा नगना स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दधान् महादेव प्रमोददा सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी एकवेणी जपाकर्णा पुरा नगना स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दधान् महादेव प्रमोददा सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी। एकवेणी जपाकर्णा पुरानगनाखरा स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दधान् महादेव प्रमोददा। सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी। एकवेणी जपाकर्णा पुरानगनाखरा स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दधान् महादेव प्रमोददा। सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी। एकवेणी जपाकर्णा। पुरानगनाखरा स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी सुवं दधान् महादेव प्रमोददा सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी एकवेणी जपाकर्णा पुरानगनाखरा स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी सुवं दधान् महादेव प्रमोददा सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी एकवेणी जपाकर्णा पुरानगनाखरा स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः। महागौरी सुवं दधान् महादेव प्रमोददा। सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे। सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी। एकवेणी जपाकर्णा पूरा नगना खरा स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः। महागौरी सुवं दधान् महादेव प्रमोददा। सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। दधानाकरपद्माभ्यामक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। पिण्डजप्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे। सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी। एकवेणी जपाकर्णा पूरा नगना खरा स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः। महागौरी सुवं दधान् महादेव प्रमोददा। सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। दधाना करपद्माभ्या मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। पिण्डज प्रवरारूढा चण्डकोपाश्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे। सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी। एकवेणी जपाकर्णा पुरा नगना स्थिता लम्बोष्टिकर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोलसल्लोह लताकण्टकभूषणा वर्धनमूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दधान् महादेव प्रमोददा। सिद्धगन्धर्वयक्षाघे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी।